नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः पञ्चषष्ठितमश्लोकः अहमत्र पठामि। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतना ह्याशु बुद्धिपर्यवतिष्ठते। अतः श्लोकस्य पदच्छेदः प्रसादे सर्वदुःखानां हानिः अस्य उपजायते प्रसन्नचेतसः हि आशु बुद्धिः पर्यवतिष्ठते। अथ अन्वयः प्रसादे सदि अस्य सर्वदुःखानां हानिः उपजायते हि प्रसन्नचेतसः बुद्धिः आशु पर्यवतिष्ठते। अनन्तरं श्लोकस्य सारांशः भवन्तः शृण्वन्तु। भगवान् कृष्णः अर्जुनं प्रति प्रसन्नतां प्राप्तस्य अवस्था कीदृशी भवतीति विवृणोति। भो अर्जुन, मनसः शान्तिः समागते सति अस्य सर्वाण्यपि दुःखानि नश्यति। यतः शान्तमानसः प्रज्ञा झटित्येव स्थैर्यं प्राप्नोति। धन्यवादः।